सभायाभ्यन्तराजुते पुण्डरीकाक्ष पुनात् पुण्डरीकाक्ष पुनात् भगवान् श्री पुण्डरीकाक्ष पुनात् ओम अपासर्पन्तु मंत्रस्य वामदेव ऋषि अनुष्ठुप् शिवो देवता भूतादिविघ्नो साधने विनियोगः वामहस्ते यक्षतान् गृहीत्वा दक्षिणहस्तेन आच्छाद्य ओम अपासर्पन्तु ते भूताये भूता भूमिशस्थिताये भूता विघ्नकर्तारः तेन नष्टन्तु शिवाज्ञापक्रामन्तु भूतानि पिशाचा सर्वतो दिशः सर्वे भद्रे पवित्रं कुरु चासनम् आधारशक्तये पृथ्वे नमः सर्वोपचारार्थे गन्धाक्षपुष्पाणि समर्पयामि नमस्करोमि समुद्रवशने देवी पर्वतस्तनमण्डिते विष्णुपत्नीं नमस्तुभ्यं पादस्पर्शं क्षमस्व मे ॐ धनुर्धराय विद्महे सर्वसिद्धेश्वराय धीमहि तन्नो धरा प्रचोदयात् पृथ्वे नमः मन्त्रपुष्पाञ्जलिं समर्पयामि दीपस्य देवताभ्यो नमः ॐ तीक्ष्णदष्टमहाकाय कल्पान्तदहनोपमा भैरवाय नमस्तुभ्यम् अनुज्ञानदातुमर्हसि वाणस्यां भैरवो देवः संसारभयनाशनः अनेकजन्मकृतं पापं स्मरणेन विनश्यति दीपस्य देवताभ्यो नमः सर्वोपचारार्थे गन्धाग्निगरुडध्वजा मङ्गलं पुण्डरीकाक्षो मङ्गलायतनं हरि सर्वोपचारार्थे गन्धाग्निगरुडानि समर्पयामि नमस्करोमि श्रीविष्णुवाहं प्रणमामि भक्त्यादरपाठनं दुःखहरं खगेशं मनोहरं वायुसमानवेगं छन्दोमयं ज्ञानधनं प्रशान्तं विष्णुभद्राय शान्ताय बलबुद्धियुताय च पक्षेन्द्राय निवेगाय गरुडाय नमो नमः घण्टस्था गरुडाय नमः मंत्रपुष्पायस्तौखदे खनितास्मेच्छत्वा खनाम्यहम् अतो त्वन्दीर्घायुर्भूत्वा शतबलशाविरोहतात् पुनस्त्वादित्यार्द्रावसवः समिन्धतां पुनर्ब्रह्माणो वसुनीतटकेः घृतेन त्वं तन्वं वर्धयस्व सत्याः सन्तु यजमानस्य कामाः हस्ते क्षतपुष्पाणि गृहीत्वा गौरीं गणपतिं च ध्यायेत् हरिः ॐ स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदश्वा मरुतः वृष्टिमातरः सुभञ्जावानो विदधि कुजग्मयः अग्निदिव्या मनवः सूरचक्षसो विश्वेनो दिव्या अवसागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभृजत्राः स्थिरैरङ्गस्तुष्टवाकुंशस्थानो मृव्यासे महिति वाहिदण्डदायुः शतमिन्नो शरदो अन्तिदेवाटत्रानशकराजरसन्तनूनां पुत्राशोडत्रपितरो भवन्ति मानो मद्यारीरिकता युर्गन्तोः अदित्रदौरदितिरन्तरिक्षमदितिर्माता शपिता शपुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं जतो यतः समीहसे ततो नो अभयं कुरु षण्णः कुरु प्रजाभ्यो भयन्नः पशुभ्यः विश्वानित्यैव सवितर्दुरितानि परासुव जडभद्रन्तन्न आसुवा द्यौहौ शान्तिरन्तर्कगौ शान्तिः पृथिवी शान्तिरापः शान्तिरौषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवा शान्तिर्ब्रह्म शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि ॐ शान्तिः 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 शान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु ॐ श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः श्रीपुरन्दराभ्यां नमः मातृपदशरणकमलेभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः भूतानि पिशाचा सर्वतो दिशा सर्वेषां विरोधेन यज्ञकर्म समारभे ओं प्राच्ये नमः ओं वाच्ये नमः ओं प्रतीच्ये नमः मुदीच्ये नमः ओं मूर्ध्वाय नमः शेषे यज्ञभूमे नमो नमः ओं शिवाय शिवतराय च स्वाहा ओं हरिः ओं अम्बे अम्बिके अम्बालिके नमानेति कश्चन सहस्रस्य स्वगः सुभद्रिकां पीडवासनिं स्वाहा।